नमस्ते प्रिय प्रेक्षक अत्र श्रीमद मेल्पत्तूर् नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् ऋषभयोगीश्वरचरितमिति विंशतितम दशकात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि। अभिष्ठुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते। अथ श्लोकस्य पदच्छेदः। अभिष्ठुतः तत्र मुनीश्वरैः त्वं राज्ञः स्वतुल्यं सुतम् अर्थ्यमानः स्वयं जनिष्ये अहम् इति ब्रुवाणः तिरोदधाः बर्हिषि विश्वमूर्ते। अनन्तरं श्लोकस्य अन्वयः। हे विश्वमूर्ते तत्र मुनीश्वरैः अभिष्ठुतः राज्ञः स्वतुल्यं सुतम् अर्थ्यमानः अहं स्वयं जनिष्ये इति ब्रुवाणः त्वं बर्हिषि तिरोदधाः। अन्ते श्लोकस्य सारांशश्च। भो विश्वस्वरूपिन् भगवन् तत्र यज्ञभूमौ मुनीन्द्रैः स्तूयमानं भवन्तं प्रति भवसदृशं पुत्रम् अभिलषामीति नाभिराजस्य अपेक्षां स्वीकृत्य अहं स्वयमेव जन्म प्राप्नुयाम् इति अनुगृह्य भवान् अग्नौ तिरोभूतः आसीत्। धन्यवादः।